ज्ञानदीपं शिवं शिवं सौराष्ट्रसुन्दरं सौमनाथेश्वरं श्रीशैलमन्दिरं श्रीमल्लिकार्जुनम् उज्जयिनीपुरमहाकाळेश्वरं वैद्यनाथेश्वरं महाभीमेश्वरम् अमरलिङ्गेश्वरं रामलिङ्गेश्वरं काशीविश्वेश्वरं परं कृष्णेश्वरं त्र्यम्बकाधीश्वरं नागलिङ्गेश्वरं लिंगात्मकं ज्योतिलिंगात्मकं वायुलिंगात्मकं आत्मलिंगात्मकं अखिललिंगात्मकं अग्निसोमात्मकं नमः सोमाय च सौम्याय च भव्याय च भाग्याय च शांताय च शौर्याय च योगाय च भोगाय च कालाय च कांताय च रम्याय च गम्याय च ईशाय च श्रीशाय च शर्वाय च सर्वाय च